अथ पातञ्जलयोगसूत्राणि अथ समाधिपादः अथ योगानुशासनम् योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिः सारूप्यमितरत्र वृत्तयः पञ्चतयः क्लिष्टाः प्रमाणविपर्ययविकल्पनिद्रास्मृतयः प्रत्यक्षानुमानदागमः प्रमाणानि विपर्ययो मिथ्याज्ञानमतद्रूपं प्रतिष्ठम् शब्दज्ञानानुपाति वस्तुशून्यो विकल्पः अभाव प्रत्ययादालम्बनात् वृत्तिर्निद्रा अभाव प्रत्ययालम्बना वृत्तिर्निद्रा अनुभूत विषयान् सप्रमोषः स्मृतिः अभ्यास वैराग्याभ्यां तन्निरोधः तत्र स्थितो यत्नोऽभ्यासः स तु दीर्घकालनैर्यन्तरसत्कार सेवितो दृढभूमिः दृष्टानुश्राविकविषयत्वितृष्णस्य वशीकारसंज्ञा वैराग्यम् तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यम् वितर्क